जगद्गुरुं श्रीकृष्णं वन्दे जगद्गुरुम्। वसुदेवसुतं देवं कंसचानूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। श्रीपरमात्मने नमः। अथ अष्टादशोऽध्यायः। अर्जुनवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च हृषीकेश पृथक् केशिनिषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं न्यसन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदान तपः कर्म न त्याज्यमिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमो त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। यज्ञदान तपः कर्म न त्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणाम्। एतन्यापि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहातस्य परित्यागस्तामसः परिकीर्तितः। दुःखमित्येव यत् कर्मं कायाक्लेश भयात् त्यजेत् सा कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत् कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव स्वत्यागः सात्विको मतः। न द्वेष्ट्य कुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः। नो हि देहभृता शक्यं त्यक्तुं कर्मण्यशेषतः यस्तु कर्मफलत्यागी स्वत्यागीत्यभिधीयते। अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रीत्य न तु सन्न्यासिनां क्वचित्। पंचैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतं ते प्रोक्तानि सिद्ध्ये सर्वकर्मणाम्। अधिष्ठानं तथा कर्ता करणं च पृथग्वधं विविधाश्च पृथक् चेष्टा देवं चैवात्र पंचमम्। शरीरवाङ्गमनोभिर्यत् कर्म प्रारभते नरः नय्यं वा विपरीतं वा पंचैते तस्य हेतवः। तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वं न सपश्यति दुर्मतिः। यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमां लोकान् न हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रह। ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसंख्याने यथावत् शृणुतान्यपि। सर्वभूतेषु येनैकं भावमव्ययमीक्षते अभिव्यक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। पृथक्त्वेन तो यज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम्। यत्तु कृतस्नवदे कस्मिन् कार्ये शक्तमहेतुकम् अत सत्त्वार्थवदल्पं च तत्तामसमुदाहृतम्। नियतं संगरहितं रागद्वेषतः कृतम् अफलप्रेप्सुना कर्मो यत् तत्सत्त्विकमुच्यते।
यत्तु कामेप्सुना कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राजस मुदाहृतम् और अनुबंधं क्षयं हिंसामनवेक्ष्य च पौरुषं मोहादारभ्यते कर्म यत्तत्ता सममुच्यते मुक्तसंगो नहं वादी धृत्युत्साह समन्वितः सिद्ध्य सिद्धिर्यो निर्वा निर्विकारः कर्ता सात्विक उच्यते रागी कर्म फल प्रेप्सुर्लुब्धो हिंसात्मको शुचिः हर्ष शोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्राकृतः शब्दः शठो नैष्कृति कोलशः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धेर्भेदं घृतेश्चैव गुणस्तस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धि सा पार्थ सात्वकी यया धर्मम् अधर्मं च कार्यं चाकार्यमेव च अयथात् प्रजानाति बुद्धि सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थं विपरीतांश्च बुद्धि सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रिय क्रिया योगेनाव्यभिचारिण्या धृति सा पार्थ सात्वकी यया तो धर्म कामानार्थात् धृत्या धारयते अर्जुन प्रसंगेन फलाकांक्षी धृति सा पार्थ राजसी यथा स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसी सुखं त्विदानि त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति यत्यदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धि प्रसादजम् विषयेन्द्रिय संयोगा यत्यदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसंस्मृतं यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतम् न तदस्थि पृथिव्यां वा दिवि देवेषु वा पुनः सत्वं प्रकृतिजैर्मुक्तं यदेभिः स्यास्त्रिभैर्गुणः ब्राह्मण क्षत्रिय विषं शूद्राणां च परं तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणे समोदमस्तपः शौचं क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजम् शौर्यं तेजो घृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वर भावश्च छात्रं कर्म स्वभावजं कृषि गौरक्षवाणिज्यं वैश्य कर्म स्वभावजं परिचर्यात्मकं कर्मं शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिः लभते नरः स्वकर्मनिरतः सिद्धि यथा विन्दति तक्षणो यत्तः प्रवृत्तिभूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्चं सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात्वनिश्चितात् स्वभावनियतं कर्म कुर्वन्नोप्नाति किल्बिषम् सहजं कर्म कौन्तेय स्वदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निर्निवावृता अशक्तबुद्धि सर्वत्र जितात्मा विगतस्पृहः नैष कर्म सिद्धिं परमां संन्यासेनाधिगच्छति
सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे। समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा। बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयान् सत्वक्त्या रागद्वेषो व्युदस्य च। विविक्तसेवी लब्धासि यत् वाक्कायमानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः। अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शांतो ब्रह्मभूयाय कल्पते। ब्रह्मभूतः प्रसन्नात्मा नो शोचति नो कांक्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम्। भक्त्या मामभिजानाति यावान्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम्। सर्वकर्माण्यपि सदा कुर्वाणो मदव्यापाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम्। चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव। मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तिरिष्यसि अथ चेत्त्वम् अहंकारं श्रेयसि विनङ्क्षसि। यदहंकारमाश्रित्य नो युत्यस्य इति मन्यते मिथ्येव व्यवसायास्ते प्रकृतिस्त्वं नियोच्यति। स्वभावजेन कौन्तेय निबद्धः स्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यसि वशोऽप्येतत्। ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामया सर्वभूतानि यन्त्रारूढानि मायया। तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परं शान्ति स्थानं प्राप्स्यसि शाश्वतम्। इति ते ज्ञानमाख्यातं गुह्याद् गुह्यतरं मया विमृशस्येतदशेषेण यथेच्छसि तथा कुरु। सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम्। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामैवैष्यसि सत्यं ते प्रतिजाने प्रियोषि मे। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। इदं ते नातपस्काय न भक्ताय कदाचन न चाशुश्रूषवे वाच्यं न च मां योऽभ्यसूयते। य इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामेवैष्यत्य संशयः। न च तस्मान्मानुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मान् दन्यः प्रियतरो भुविः। अध्येष्यते च य इमं धर्म्यं संवादमावयो ज्ञानयज्ञेन तेनाह मिष्टस्यामिति मे मतिः। श्रद्धावान् यशूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभां लोकान् प्राप्नुया पुण्यकर्मणाम्। कच्चिदेतच्छ्रुतं पार्थं त्वयैकाग्रेण चेतसा कच्चिदाज्ञानसम्मोहः प्रणष्टस्ते धनञ्जयः। अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धा त्वत्प्रसादान्यमयाच्युत अस्थितोऽस्मि गतसन्देहः करिष्ये वचनं मम। संजय उवाच इत्यहं
वासुदेवस्य पार्थस्य च महात्मनः संवादमेमं श्रौतमद्भुतं रोमहर्षणं व्यासप्रसादात् श्रुत्वा ते वानेतादुमहिमं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयतं स्वयं राजन्य संस्मृत्य संवादमिमम् अद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राज्यं हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्री विजयो भूते ध्रुवानीतिरमतिर्मम यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानीतिरमतिर्मम ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्णार्जुन संवादे मोक्ष संन्यास योगे नाम अष्टादशमोऽध्यायः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानीतिरमतिर्मम।